गोपालस्य श्रेष्ठता। दृढसङ्कल्पः त्रिविक्रमः पुनरपि वृक्षस्य समीपं गत्वा वृक्षम् आरुह्य शाखायां लम्बमानं शवं स्कन्धे आरोप्य अधः आगतवान्। ततः मौनेन श्मशानाभिमुखं प्रस्थितवान् च। तदा शवान्तर्गतः वेतालः अवदत्, अये राजन्, कृताः प्रयत्नाः सर्वे विफलाः चेदपि पुनः पुनः प्रयत्नं कुर्वतः एतस्मिन् भयजनके घोरे श्मशानमार्गे मध्यरात्रे निर्भयं सञ्चरतः भवतः सङ्कल्पदृढता श्लाघनीया एव। किन्तु भवता स्मर्तव्यं यत् यस्य विवेचनाशक्तिः न भवति, यस्य च दूरदृष्टिः न भवति, तस्य एतादृशी सङ्कल्पदृढता व्यर्थश्रमाय हानये च भवेत् इति। अत्र गोपालस्य कथा एव उदाहरणम्। धनसम्पादनार्थं निरन्तरप्रयत्नं कृतवान् अपि गोपालः विवेचनशक्तेः अभावतः प्राप्तस्य अपि अवकाशस्य सदुपयोगं स्वीकर्तुं न शक्तवान्। भवतः मार्गायासपरिहारार्थं तस्य कथां विस्तरेण श्रावयामि, श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथा आरब्धा। गोपालः कश्चन सज्जनः। माधवपुरस्य सर्वे जनाः तस्मिन् विशेषतः स्निह्यन्ति स्म। कदाचित् गोपालस्य मनसि भावना उत्पन्ना यत् मया प्रभूतं धनं सम्पादनीयं, श्रेष्ठः इति कीर्तिः सम्पादनीया च इति। अतः सः तदीयग्रामे एव स्थितस्य रामशर्मा नामकस्य पण्डितस्य गृहं गतवान्। गोपालस्य अपेक्षां श्रुत्वा रामशर्मा कांश्चन प्रश्नान् पृष्टवान्। कांश्चन शास्त्रविषयान् अपि सप्ताहाभ्यन्तरे बोधितवान्। सप्ताहानन्तरं सः गोपालम् उद्दिश्य, वत्स, पाण्डित्यप्राप्त्यर्थं भवतः सामर्थ्यम् अपर्याप्तम्, किन्तु भवतः कण्ठः सुमधुरः अस्ति। त्रिपुरनगरे रागप्रियः नाम सङ्गीतविद्वान् अस्ति। भवान् तत्सकाशात् सङ्गीतं जानातु इति उक्तवान्। गोपालः त्रिपुरनगरं गत्वा रागप्रियं दृष्ट्वा स्वस्य अपेक्षां निवेदितवान्। रागप्रियः गोपालं सप्ताहं यावत् सङ्गीतं बोधितवान्। भोः, यद्यपि भवतः कण्ठः सुमधुरः अस्ति, तथापि सङ्गीताभ्यासार्थं एषः अनर्हः एव। भवतः अङ्गुलयः दीर्घाः, चित्रलेखनार्थम् अनुकूलाः च सन्ति। अतः भवान् विजयपुरं गच्छतु। तत्र सुरेखः नाम कश्चन श्रेष्ठः चित्रकलानिपुणः अस्ति। ततः भवान् चित्रकलाम् अभ्यस्यतु इति सूचितवान्। गोपालः सुरेखसमीपं गतवान्। सुरेखः अपि सप्ताहं यावत् गोपालं परीक्ष्य, भोः, चित्रकारः ऊहाशक्तिमान् भवेत्, द्रष्टुं सर्वमपि तस्य स्मृष्टिपटले चित्ररूपेण तिष्ठति चेदेव सः चित्राणि लेखितुं शक्नोति। भवतः ऊहाशक्तिः इदानीं दुर्बला अस्ति। ऊहाशक्तिः आदौ वर्धनीया भवता। शास्त्राध्ययनात् सा शक्तिः वर्धिष्यते। अतः भवान् माधवपुरस्य पण्डितस्य रामशर्मणः शिष्यत्वं प्राप्य कानिचन वर्षाणि श्रद्धया अध्ययनं करोतु इति बोधितवान्। माधवपुरात् स्वस्य आगमनं, रामशर्मणा कृतं पाठननिराकरणं च वक्तुम् अनिच्छन् गोपालः सुरेखाय कृतज्ञतां समर्प्य ततः स्वगृहं प्रति प्रस्थितवान्। अहम् एतस्मिन् जन्मनि महापुरुषत्वं प्राप्तुं प्रायः न शक्नोमि इति चिन्तयन् नितरां निराशः जातः सः।
यावत् सः ग्रामसमीपं प्राप्तवान् तावता अनतिदूरात् किञ्चन आक्रन्दनं श्रुतम्। रक्षताम् रक्षताम् इति गोपालः शब्दस्य दिशि गच्छन् पुरतः दृष्टिं प्रसारितवान्। समीपस्थे गर्ते कश्चन सन्यासी पतितः आसीत्। गोपालः गर्तसमीपं गत्वा पतितस्य उन्नयनार्थं हस्तं प्रसारितवान्। किन्तु उभयोः मध्ये स्थितस्य अन्तराधिक्यस्य कारणतः महता प्रयत्नेन अपि पतितस्य हस्तं स्प्रष्टुं न शक्तवान् सः। मित्र, अलं भीत्या समीपे कुत्रापि दण्डः, वृक्षशाखा, बलवती लता वा स्यात् एव, तत्साहाय्येन भवन्तम् उन्नेष्यामि इति उक्तवान् गोपालः। भवान् एतावत् उक्तवान् किल, तावता अहं सन्तुष्टः अस्मि इति उक्तवान् सः पुरुषः। ततः सः पुरुषः स्वयम् उपरि आगतवान्। अनन्तरक्षणे सः गर्तः अदृश्यतां गतः। एतद् दृष्ट्वा नितराम् आश्चर्यम् अनुभवन् गोपालः, भवान् महामहिमान्वितः इति भासते, तथापि सामान्येन इव रक्षताम् इति आक्रन्दनं किमर्थं कृतं भवता इति पृष्टवान्। तदा सः मनुष्यः हसन्, अहं कश्चन सन्न्यासी, अपूर्वाः शक्तयः मदधीनाः सन्ति। प्रतिदिनम् अपि अहम् एकस्य सज्जनस्य अपेक्षां पूरयामि, अतः एव गर्तं निर्माय आक्रन्दनं करोमि। सज्जनः अदृष्टशाली मम आक्रन्दनं श्रुत्वा मत्समीपम् आगच्छति। अद्य अदृष्टशाली भवान् आगतः, अतः अपेक्षितं वरं प्रार्थयताम् इति उक्तवान्। एतत् श्रुत्वा गोपालः दीर्घं निश्वस्य, महापुरुषत्वं प्राप्तव्यं, प्रभूतं धनं सम्पादनीयं च इति बहोः कालतः मम अपेक्षा। तस्याः पूर्णार्थं मया कश्चन प्रयत्नः कृतः अपि इति उक्त्वा आत्मना कृतान् प्रयत्नान् सर्वान् विस्तरेण निवेदितवान्। सन्यासी गोपालस्य शिरसि हस्तं संस्थाप्य, एतत् क्षणे एव भवान् महापण्डितम् अपि जेतुं समर्थः पण्डितः जातः अस्ति। सङ्गीते, चित्ररचनायां चापि भवत्सदृशः अन्यः न भविष्यति इति उक्तवान्। गोपालः सन्यासिनं साष्टाङ्गं नमस्कृतवान्। तम् आशिषा अनुगृह्य सन्यासी, भवान् स्वश्रेष्ठताकारणतः एव धनं सम्पादयितुम् अर्हति, न तु पाण्डित्यप्रबलात्। सर्वदा स्मर्तव्यम् एतत् इति उक्तवान्। सन्यासिनः अनुज्ञां प्राप्य ततः प्रस्थितः गोपालः रामशर्मणः समीपं गत्वा, श्रीमन्, पाण्डित्यप्राप्तियोग्यता मम नास्ति इति उक्तवान् आसीत् खलु भवान्, किन्तु प्रयत्नः दैवानुग्रहः च यदि स्यात् तर्हि असाध्यं किं वा स्यात्। मया पाण्डित्यं प्राप्तम् अस्ति इदानीं। पाण्डित्यस्य अभावः इदानीं भवति एव स्यात्, न तु मयि। अहं कांश्चन प्रश्नान् पृच्छामि, उत्तरं ददातु तावत् इति उक्तवान्। गोपालः कांश्चन प्रश्नान् पृष्टवान्। एकस्य अपि उत्तरं वक्तुम् अशक्तः रामशर्मा कोपेन, भवान् एव एतेषाम् उत्तरं वदतु इति उक्तवान्। गोपालः यथायोग्यम् उत्तरम् उक्तवान्। एतत् श्रुत्वा रामशर्मा, भवतः पाण्डित्यम् असाधारणम्, एतादृशं ज्ञानं मया प्रायः एतस्मिन् जन्मनि प्राप्तुं न शक्यते इति उक्तवान्। गोपालः ततः त्रिपुरानगरं गत्वा रागप्रियं दृष्ट्वा नमस्कृत्य, भवान् किञ्चन गीतं गायतु, तत्र कोऽपि दोषः अस्ति चेत् अहं सूचयिष्यामि इति उक्तवान्। रागप्रियः उत्तमरीत्या एकं गीतं गीतवान्। तत् श्रुत्वा गोपालः, सामान्यानां दृष्ट्या एतत् उत्तमम् एव स्यात् नाम, किन्तु विद्वांसः अत्र दोषं पश्यन्ति एव इति उक्त्वा तदेव गीतं परिष्कृतरागेण गीतवान्।
तदा रागप्रियः आदरेण नमस्कृत्य महानुभाव, भवता इदानीं यत् नैपुण्यं प्रदर्शितं तादृशं नैपुण्यं प्रायः आजीवनं प्रयत्नः कृतः चेदपि मया न प्राप्येत। पूर्वं भवद्विषये यत् उक्तं तद्विषये क्षमां याचे इति उक्तवान्। अनन्तरं गोपालः विजयपुरीं गत्वा सुरेखं दृष्ट्वा तेन रचितेषु चित्रेषु यथोचितं परिवर्तनं सूचितवान्। तस्मात् चित्रे यत् अपूर्वं सौन्दर्यं दृष्टं ततः आश्चर्यचकितः सुरेखः, भवान् देवांशसम्भवः एव। एतादृशं चित्रं मानवमात्रेण प्रायः लेखितुं न शक्यते इति उक्तवान्। इदानीम् अहं पूर्णरूपेण महापुरुषः जातः अस्मि इति भावनां प्राप्तवान् गोपालः। एतस्याः श्रेष्ठतायाः आधारेण मया प्रभूतं धनं सम्पादनीयम् इति निश्चितवान् सः। विजयपुरे विमलानन्दः नाम धनिकः आसीत्। सः पण्डितान् आदरेण पश्यन् पुरस्कारदानेन सत्करोति स्म। गोपालः तस्य समीपं गत्वा स्वस्य पाण्डित्यं प्रदर्शितवान्। गोपालस्य पाण्डित्यं दृष्ट्वा सन्तुष्टः विमलानन्दः, श्रीमन्, पण्डितस्य भवतः दर्शनतः मम जीवनं सार्थकं जातम्। अद्यावधि कस्मैचित् अपि अदत्तम् अपूर्वं पारितोषिकं भवते दास्यामि इति उक्त्वा एकं ताडग्रन्थं दत्त्वा वेदव्यासस्य कथनस्य अनुगुणं गणपतिना यः महाभारतग्रन्थः लिखितः सः एव एषः। पूर्वार्जितपुण्यवशात् अस्मत्पूर्वजः कश्चित् एतं ग्रन्थं प्राप्तवान् आसीत्। ततः आरभ्य अद्यपर्यन्तं स च ग्रन्थः सुरक्षिततया स्थापितः आसीत् मम गृहे। तम् एव भवते अर्पितवान् अस्मि इति उक्तवान्। प्रभूतं धनं प्राप्येत इति निरीक्षितवता गोपालेन ताडग्रन्थः प्राप्तः आसीत्। तस्मात् खिन्नः जातः सः। धनं याचितुम् अशक्नुवन् गोपालः ततः प्रस्थितवान्। तत्समये विमलानन्दः, श्रीमन्, पार्श्वग्रामे मम सहोदरः भ्रमरानन्दः निवसति। सङ्गीतं तस्य प्राणायते। भवान् तु सङ्गीते अपि निपुणः। पाण्डित्येन भवान् मां यथा तोषितवान् तथा यदि मम सहोदरम् अपि तोषयेत् तर्हि वरं स्यात् इति सूचितवान्। गोपालः भ्रमरानन्दसमीपं गत्वा स्वस्य सङ्गीतनैपुण्यं प्रदर्शितवान्। एतत् श्रुत्वा नितरां सन्तुष्टः भ्रमरानन्दः, भवादृशः सङ्गीतविद्वान् इतः पूर्वं मया न दृष्टः एव। यदि अहं धनं दद्यां तर्हि भवतः प्रतिभायाः अवमाननं कृतं स्यात्। अतः अद्यावधि अन्यस्मै कस्मैचित् अपि यादृशम् उपायनं न दत्तं तादृशं ददामि भवते इति उक्त्वा एकां लघुकांस्यपेटिकां दत्तवान्। एषा कांस्यपेटिका अस्मत्पूर्वजैः कथञ्चित् प्राप्ता। एताम् उद्घाट्य कर्णस्य समीपं नयामः चेत् त्यागराजस्य कण्ठस्वरः श्रूयते। एतस्य स्वामिना यस्य रागस्य श्रवणस्य इच्छा प्राप्यते सः एव रागः त्यागराजस्वरेण श्रूयते तेन इति उक्तवान् भ्रमरानन्दः। धनम् आवश्यकम् इति प्रष्टुम् अशक्नुवन् ततः प्रस्थितवान् गोपालः। तदा भ्रमरानन्दः, श्रीमन्, मम अग्रजः चित्रानन्दः पार्श्वग्रामे निवसति। तं पश्यतु भवान्। चित्रकलानैपुण्येन तं तोषयतु भवान्। सः कलां प्राणप्रियां भावयति इति सूचितवान्। गोपालः चित्रानन्दसमीपं गतवान्। गोपालस्य चित्रकलाप्रावीण्यं दृष्ट्वा सन्तुष्टः चित्रानन्दः अपूर्वम् एकं चित्रं तस्मै दत्तवान्। चित्रस्य वर्णाः कदापि कान्तिहीनाः यथा न भवेयुः
तथा व्यवस्था कृता आसीत्। अत्रापि धनं न प्राप्तं खलु इति खिन्नं गोपालम् उद्दिश्य श्रीमन्, भवतः योग्यतानुगुणं धनं दातुम् एतद्देशस्य प्रभुः एव समर्थः, न अन्ये। अतः मम निवेदनं यत् भवान् महाराजं दृष्ट्वा सत्कारं प्राप्नोतु इति। सत्काररूपेण यद्धनं प्राप्यते तत् गौणं भावयन्ति कलाविदः इति अहं जानामि। तथापि राजसत्कारः गौरववर्धकः इत्यतः एव सूचयन् अस्मि इति उक्तवान्। एषः उपायः आश्रितः चेत् धनम् अवश्यं प्राप्येत इति चिन्तयन् गोपालः तदनन्तरदिने एव राजधानीं गतवान्। कस्याञ्चित् धर्मशालायां वासं कृतवान् च। तस्यां धर्मशालायां रामशर्मा, रागप्रियः, सुरेखः चापि तेन दृष्टाः। राजा कलाविदां निमित्तं स्पर्धाम् आयोजितवान् आसीत्। ये जयं प्राप्नुवन्ति ते विशेषतः सत्क्रियन्ते इति राज्ञा घोषणा कृता आसीत्। अतः एव रामशर्मादयः तत्र आगताः आसन्। गोपालस्य आगमनं दृष्ट्वा ते म्लानमुखाः सन्तः, अन्यैः सह स्पर्धमानाः वयं कदाचित् जयं प्राप्नुयाम, किन्तु महाशक्तिमन्तं भवन्तं जेतुं वयं सर्वथा न शक्नुमः, अतः अद्यैव प्रतिगमिष्यामः वयम् इति उक्तवन्तः। एते स्वप्रयत्नेन स्वक्षेत्रे प्रावीण्यं सम्पादितवन्तः सन्ति। अहं तु अदृष्टकारणतः विद्यासु नैपुण्यं प्राप्तवान् अस्मि इति चिन्तयन् गोपालः तान् उद्दिश्य, भवन्तः त्रयः अपि मम गुरुतुल्याः। भवत्कारणतः एव मया एषा उन्नतिः प्राप्ता। अतः अहं स्पर्धायां भागं न ग्रहीष्यामि। यदि भवन्तः जयं न प्राप्नुयुः तर्हि जितवतः अहं जेष्यामि इति उक्तवान्। एतत् श्रुत्वा रामशर्मा, रागप्रियः, सुरेखः च सन्तुष्टाः। अनन्तरकाले प्रवृत्तासु स्पर्धासु ते एव जयं प्राप्तवन्तः। तेषु एकैकः अपि पारितोषिकरूपेण 1,00,000 सुवर्णनाणकानि प्राप्तवान्। ततः प्रतिगमनसमये ते त्रयः अपि गोपालम् उद्दिश्य, वयं भवते किञ्चित् धनं दातुम् इच्छामः इति उक्तवन्तः। तदा गोपालः, ललाटे यथा लिखितं भवति तथा धनं प्राप्यते, अहं दानरूपेण धनं प्राप्तुं न इच्छामि इति उक्तवान्। दानरूपेण धनस्वीकरणं मास्तु, धनं स्वीकृत्य किमपि साहाय्यं करोतु इति उक्तवन्तः ते त्रयः। तेषां विचारः आसीत् यत् अस्माभिः अज्ञातः अस्मद्विद्यासम्बन्धी कोऽपि विचारः गोपालतः ज्ञातव्यः इति। किन्तु तेषां कथनस्य तात्पर्यम् अन्यथा गृह्णन् गोपालः, साहाय्यार्थं मत्समीपे किम् अस्ति? वेदव्यासीयः ताडग्रन्थः, त्यागराजीयः गानपेटिका, अजन्तच्चित्रं च अस्ति, तावदेव इति उक्तवान्। एतत् श्रुत्वा आश्चर्यम् अनुभवन्तः ते, के ते, किं तेषां वैशिष्ट्यम् इति कुतूहलेन पृष्टवन्तः। गोपालः स्वसमीपे स्थितानां वस्तूनां वैशिष्ट्यं, तेषां प्राप्तिवार्तां च विस्तरेण तान् निवेदितवान्। तदा ते त्रयः अपि आश्चर्यम् अनुभवन्तः, प्रभूतेन धनेन अपि प्राप्तुम् अनर्हाणि एतानि, अस्मासु एकैकः अपि 1,00,000 सुवर्णनाणकानि ददाति भवते, भवान् तानि अस्मभ्यं ददातु इति प्रार्थितवन्तः। गोपालः किं कर्तव्यतामूढः जातः। वयं तत्र दृश्यमानस्य कूपस्य पार्श्वे स्थितस्य वटवृक्षस्य छायायाम् उपविशाम। तत्र मम निर्णयं वदामि अहम् इति उक्त्वा ततः प्रस्थितः गोपालः बहुधा चिन्तितवान्। यदा वटवृक्षः प्राप्तः तदा सन्न्यासिनः वचनस्य तात्पर्यम् इदानीम् अवगतम् अस्ति मया।
सः सन्न्यासी कः इत्यादिकं भवन्तः मा पृच्छन्तु कृपया। भवन्तः वास्तविककलाविदः। अतः एतानि अपूर्ववस्तूनि भवतां सकाशे तिष्ठन्ति चेदेव औचित्यम् इति उक्त्वा ताळग्रन्थं, रागपेटिकां, चित्रं च दत्त्वा एकैकस्मात् अपि लक्षं सुवर्णनाणकानि प्राप्य स्वग्रामं प्रति गतवान्। वेतालः एवं कथां समाप्य अवदत्, राजन्, प्रभूतं धनं सम्पादनीयं, महापुरुषत्वं च प्राप्तव्यम् इति उद्देशेन गोपालः बहून् सम्प्रार्थ्य निराशां प्राप्य अन्ते सन्न्यासिनः अनुग्रहतः महापण्डितम् अपि जेतुं शक्तिं प्राप्तवान्। किन्तु शक्तेः उपयोगः तेन योग्यक्रमेण न कृतः इति भाति मम। यदि राजसभायां स्पर्धायां सः भागम् अग्रहीष्यत् तर्हि पुरस्कारम् अवश्यं प्राप्स्यत्। तथापि कलाविद्भ्यः अपूर्वाणां वस्तूनां दानात् यानि 3 लक्षं सुवर्णनाणकानि प्राप्तानि ततः एव सन्तुष्टः जातः सः। अत्र तदीयः अविवेकः मन्दमतित्वं च कारणं खलु। किमर्थं सः अपूर्वाणि वस्तूनि तेभ्यः दत्तवान्? किं तेषां वस्तूनां मूल्यं न जानाति स्म सः? मम एतेषां प्रश्नानाम् उत्तरं जानन् अपि यदि भवान् न वदेत् तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इति। तदा मौनं स्थातुम् अशक्तः त्रिविक्रमः उक्तवान्, सन्न्यासी महापण्डितानाम् अपि जयार्थम् अपेक्षितां शक्तिं यद्यपि गोपालाय दत्तवान् आसीत्, तथापि धनप्राप्तिविषये कश्चन नियमः सूचितः आसीत् तेन। स्वश्रेष्ठताकारणतः एव भवान् धनं सम्पादयितुम् अर्हति, न तु पाण्डित्यबलात् इति उक्तवान् आसीत् सः। एतज्जानन् एव गोपालः रामशर्मादीनां जयार्थं प्रयत्नं न कृतवान्। एवं कुर्वन् सः स्वश्रेष्ठतां निरूपितवान्। मत्समीपे स्थितानि वस्तूनि कलाकाराणां दृष्ट्या अत्यपूर्वाणि। तानि ते प्राणेभ्यः प्रियं भावयेयुः। मम तु पाण्डित्यं न प्रयत्नेन प्राप्तम्, अपि तु आकस्मिकं तत्। अतः तानि वस्तूनि यदि समर्थकलाविदां समीपे स्युः तर्हि एव शोभा इति चिन्तयित्वा सः तानि तेभ्यः दत्तवान्। ते यानि 3 लक्षं सुवर्णनाणकानि प्रीत्या दत्तवन्तः, ततः एव तृप्तः जातः च इति। एवं वदता त्रिविक्रमेण मौनभङ्गः कृतः आसीत्। अतः शवान्तर्गतः वेतालः ततः अदृश्यः भूत्वा यथापूर्वं वृक्षस्य शाखाम् अवलम्बितवान्।